िल्वाष्टोत्तरशतनामस्तोत्रं पठिस्तुन्नवारु बालसुब्रह्मण्यं कलवलपल्लि सामप्रियं सर्वमयं भस्माद्धूलितविग्रहं मृत्युञ्जयं लोकनाथम् एकबिल्वं शिवार्पणं दारिद्र्यदुःखहरणं रविचन्द्रानलेक्षणं मृगपानिं चन्द्रमौलिम् एकबिल्वं शिवार्पणं सर्वलोकभयाकारं सर्वलोकैकसाक्षिणम् निर्मलम् निर्गुणाकारम् एकबिल्वम् शिवार्पणम् सर्वतत्त्वात्मकम् साम्बम् सर्वतत्त्वविदूरकम् सर्वतत्त्वस्वरूपञ्च एकबिल्वं शिवार्पणम् सर्वलोकगुरुं स्थाणुं सर्वलोकवरप्रदं सर्वलोकैकनेत्रञ्च एक एकबिल्वं शिवार्पणम् <coughs> मन्मथोद्धरणं शैवं भववर्गं परात्मकम् कमलाप्रियपूज्यञ्च एकबिल्वं शिवार्पणं तेजोमयं महाभीमं उमेशं भस्मलेपनं भवरोगविनाशं च एकबिल्वं शिवार्पणं स्वर्गापवर्गफलदं रघुनाथवरप्रदम् गरा च सुताकान्तम् एकबिल्वं शिवार्पणम् मञ्जीरपादयुगणम् सुफलक्षणलक्षितम् फणिराजविराजन् एकबिल्वं शिवार्पणम् निरामयं निराधारं निस्सङ्गं निष्प्रपञ्चकं तेजोरूपं महारौद्रम् एकबिल्वं शिवार्पणम् ോകൈകരം മാതരം സർക്കൈകനഥം ചേക്കിം ശിവാർപ്പണം चित्राम्बरं निराभासं वृषभेश्वरवाहनं नीलग्रीवं चतुर्वक्त्रम् एकबिल्वं शिवार्पणं रत्नकञ्चुकरत्नेशं रत्नकुण्डलमण्डितं नवरत्नकिरीटञ्च एकबिल्वं शिवार्पणम् दिव्यरत्नाङ्गुलीस्वन्दं कण्ठाभरणभूषितं नानारत्नमणिमयम् एकबिल्वं शिवार्पणं रत्नाङ्गुलीयबिलसत्करशाखानकप्रभं भक्तमानसगेहञ्च एकबिल्वं शिवार्पणम् ङ्गभागविलसम्बिका वीक्षणप्रियं पुण्डरीकनिभाक्षं च एकबिल्वं शिवार्पणं सम्पूर्णकामदं सौख्यं भक्तिष्टफलकारणं सौभाग्यदं हितकरम् एकपिलं शिवार्पणम्